संकल्पमसो यतज्ञानमुदचेतो धितिजतो निरन्तरमृतं प्रजातो यमानरिजयति नदनक्रियते तन्मे मनः शिवसङ्कल्पमसो येनेदं भूतं भुवनं भव्यं तद्गरितं तेन सर्वं भवतेन निर्णयते सप्तहोता तन्मे मनः शिवसङ्कल्पमसो यस्मिन् च सामयजुगं कीलकन्नकृतिशतारतनादिवाराय चित्तगुं सर्वभूतं प्रजानं तन्मे मनः शिवसङ्कल्पमसो सुकारतिरस्वारहरिस्वानि वचनमनुज्ञाने नीयते विष्णुमादिना इव प्रतिसन्दनं चैनं चरितं तन्मे मनः शिवसङ्कल्पमस्तु हरि ओं दाससेदगा दुर्गा भूमिको सर्वजन मुरुगा